श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 11शततमः सर्गः। रामकृतः ब्रह्मास्त्रेण रावणवधः। अथ संस्मारयामास राघवं मातलिस्तदा अजानन्निव किं वीर त्वमेनम् अनुवर्तसे। विसृजास्मै वधाय त्वम् अस्त्रं पैतामहं प्रभो विनाशकालः कथितः यः सुरैः सोऽद्यवर्तते। ततः संस्मारितो रामः तेन वाक्येन मातलेः जग्राह सशरं दीप्तं निःश्वसन्तमिवोरगम्। यमस्मै प्रथमं प्रादातु अगस्त्यो भगवान् ऋषिः ब्रह्मदत्तं महाबाणम् अमोघं युधि वीर्यवान्। ब्रह्मणा निर्मितं पूर्वम् इन्द्रार्थम् अमितौजसा दत्तं सुरपतेः पूर्वं त्रिलोकजयकाङ्क्षिणः। यस्य वाजेषु पवनः फले पावकभास्करौ शरीरमाकाशमयं गौरवे मेरुमन्दरौ। जाज्वल्यमानं वपुषा सुपुङ्खं हेमभूषितं तेजसा सर्वभूतानां कृतं भास्करवर्चसम्। सधूममिव कालाग्निं दीप्तम् आसीविषं यथा परनागाश्ववृन्दानां भेदनं क्षिप्रकारिणम्। द्वाराणां परिघाणां च गिरीणामपि भेदनं नानारुधिरसिक्ताङ्गं मेदोदिग्धं सुदारुणम्। वज्रसारं महानादं नानासमिति दारणं सर्ववित्रासनं भीमं स्वसन्तमिव पन्नगम्। कङ्कगृध्रबकानां च गोमायुगणरक्षसां नित्यं भक्षप्रदं युद्धे यमरूपं भयावहम्। नन्दनं वानरेन्द्राणां रक्षसाम् अवसादनं वाजितं विविधैर्वाजैः चारुचित्रैर्गरुत्मतः। तमुत्तमेषुं लोकानाम् इक्ष्वाकुभयनाशनं द्विषतां कीर्तिहरणं प्रहर्षकरमात्मनः अभिमन्त्र्य ततो रामः तं महेशुं महाबलः वेदप्रोक्तेन विधिना सन्दधे कार्मुके बली। तस्मिन् सन्धीयमाने तु राघवेण शरोत्तमे सर्वभूतानि वित्रेषु चचाल च वसुन्धरा। स रावणाय संक्रुद्धः भृशम् आयम्य कार्मुकं चिक्षेप परमायत्तः तं शरं मर्मघातिनम्। स वज्रैव दुर्धर्षः वज्रिबाहुविसर्जितः कृतान्त इव चावार्यः न्यपतद्रावणोरसि। स विसृष्टो महावेगः शरीरान्तकरः शरः
बिभेदहृदयं तस्य रावणस्य दुरात्मनः रुधिराक्तः स वेगेन जीवितान्तकरः शरः रावणस्य हरन् प्राणान् विवेश धरणीतलम् सशरो रावणं हत्वा रुधिरार्द्रीकृतच्छविः कृतकर्मा निभृतवत् स्वतूणीं पुनरागमत् तस्य हस्ताद्धतस्याशु कार्मुकं तत्ससायकं निपपात सह प्राणैः भ्रस्यमानस्य जीवितात् गताशुः भीमवेगस्तु नैऋतेन्द्रो महाद्युतिः पपातस्यन्दनाद् भूमौ वृत्रो वज्रहतो यथा तं दृष्ट्वा पतितं भूमौ हतशेषा निशाचराः हतनाथा भयत्रस्ताः सर्वतः सम्प्रदुद्रुः नर्दन्तश्चाभिपेतुस्तान् वानराद्रुमयोधिनः दशग्रीववधं दृष्ट्वा विजयं राघवस्य च अर्दिता वानरैर्हृष्टैः लङ्काम् अभ्यपतन् भयात् गताश्रयत्वात् करुणैः बाष्पप्रश्रवणैर्मुखैः ततो विनेदुः संहृष्टाः वानराजितकाशिनः वदन्तो राघवजयं रावणस्य च तद्वधम् अथान्तरिक्षे व्यनदत् सौम्यस्त्रिदशदुन्दुभिः दिव्यगन्धवस्तत्र मारुतः ससुखो ववौ निपपातान्तरिक्षाच्च पुष्पवृष्टिस्तदा भुवि किरन्ति राघवरथं दुरवापा मनोरमा राघवस्तव संयुक्ता गगनेऽपि च शुश्रुवे साधु साध्विति वागग्र्या देवतानां महात्मनाम् आविवेश महाहर्षः देवानां चारणैः सह रावणे निहते रौद्रे सर्वलोकभयङ्करे ततः सकामं सुग्रीवम् अंगदं च महाबलं चकार राघवः प्रीतः हत्वा राक्षसपुङ्गवम् ततः प्रजग्मुः प्रशमं मरुद्गणाः दिशः प्रसेदुर्विमलं नभोऽभवत् महीचकम्पेन च मारुतो ववौ स्थिरप्रभश्चाप्यभवद्दिवाकरः ततस्तु सुग्रीवविभीषणादयः सुहृद्विशेषाः सह लक्ष्मणास्तदा समेत्य हृष्टा विजयेन राघवं रणेऽभिरामं विधिना ह्यपूजयन् स तु निहतरिपुः स्थिरप्रतिज्ञः स्वजनबलाभिवृतो रणेरराज रघुकुलनृपनन्दनो महौजाः 13 गणैरभिसंवृतो यथेन्द्रः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 11शततमः सर्गः।